संस्कृत ईपीजी पाठशालायां भवतां समेषां स्वागतम्। अहम् अस्मि प्रोफेसर श्रियांश कुमार सिंघई, राष्ट्रीय संस्कृत संस्थानस्य जयपुर परिसरे जैन दर्शन विभागे अध्यक्षम् अस्मि। अद्य वयं सर्वदर्शन संग्रहे आर्हत दर्शनम् अधिकृत्य रत्नत्रय धर्मः इति शीर्षकम् आदाय पाठं पठामः। अर्हतः कृते यः पुरुषार्थः स पुरुषार्थः अस्माभिः धर्मरूपेण विधातुं शक्यते। कः धर्मः? रत्नत्रयो धर्मः। वस्तुतः धर्मशब्दः व्यापकः वर्तते। वस्तु स्वभावः धर्मः। प्रत्येकमपि वस्तुनि यः स्वभावः वर्तते, यं स्वभावं वस्तु धारयति स एव धर्मः। धारणात् धर्मः इति उक्तिरपि अतः एव समीचीना प्रतिभाति। धर्मेण धार्मिको भवति, धार्मिकैश्च धर्मस्य रक्षणं भवति। वयं स्मः अस्मिन् संसारे दुःखिनः प्राणिनः। इतः बहवः सन्ति जीवाः, अनन्ताः सन्ति जीवाः। तेषु मोह राग द्वेष व्यापाराः प्रबलायन्ते। तेषां प्रभावात् अस्माकं जन्म मरणञ्च भवत्येव। जन्म मरणादिकं दुःखं विगलयितुं यः धर्मः अपेक्षितो भवति स धर्मः रत्नत्रय धर्मः प्रोच्यते। रत्नानाम् इव धर्मः। सम्यक् दर्शनम् एकं रत्नं, सम्यक् ज्ञानं द्वितीयं रत्नं, सम्यक् चारित्रं च तृतीयं रत्नम् अत्र प्रज्ञापितं वर्तते। कुतः प्रज्ञापितं? सम्यक् दर्शनं, सम्यक् ज्ञानं, सम्यक् चारित्रं रत्नरूपेण। वस्तुतः आत्मनि बहवः गुणाः सन्ति। प्रत्येकमपि गुणेषु परिणमनम् अपि जायते प्रतिक्षणं। तच्च परिणमनं पर्यायः उच्यते। श्रद्धागुणः आत्मनि वर्तते, तस्य श्रद्धागुणस्य परिणामः पर्यायः वा सम्यक् दर्शनम् उच्यते। ज्ञानगुणस्य पर्यायः सम्यक् ज्ञानम् उच्यते। एतेषां समेषां पर्यायाणां समवेतत्वं मुक्तिमार्गः प्रोच्यते। सम्यक् दर्शन ज्ञान चारित्राणि मोक्षमार्गः इति वाचकाचार्यः उमास्वाती वदति। ततः सिद्ध्यति मोक्षस्य मार्गः आत्मनि भवति। आत्मा एव मोक्षमार्गः इति एतेषां त्रयाणां रत्नानां समाहारेण ज्ञायते। अतः वक्तुं शक्यते यत्र सम्यक् दर्शनं, सम्यक् ज्ञानं, सम्यक् चारित्रं च भवति तत्रैव मोक्षमार्गः अस्ति। केवलं सम्यक् दर्शनं स्यात् मोक्षमार्गः भवितुं नार्हति। केवलं सम्यक् ज्ञानं स्यात् मोक्षमार्गः भवितुं नार्हति। केवलं सम्यक् चारित्रं स्यात् मोक्षमार्गः भवितुं नार्हति। एतेषां त्रयाणां समवायः यदा भवति तदैव मोक्षमार्गः संभवति। शास्त्रेषु सम्यक् दर्शनस्य, सम्यक् ज्ञानस्य, सम्यक् चारित्रस्य बहुमीमांसा उपलभ्यते। अस्मिन् पाठे अस्माभिः सा मीमांसा किञ्चित् एव विधीयते। अनादि अज्ञः जीवः समवाप्त संगी पंचेन्द्रिय पर्यायः सम्यक् दर्शनार्थं समुद्यतः भवेत् चेत् स एव सम्यक् दर्शनं लब्धुम् अर्हति। स च जीवः लब्धक्षयोपशमः ज्ञानवान् प्रोच्यते। मन्दकषायत्वात् स विशुद्धिलब्धिसम्पन्नः अपि भवेत्। तत्त्वार्थदेशनां लब्ध्वा स जीवः स्वपरभेदविकल्पशान्तिं च विधाय अद्वैततत्त्वानुभूत्या सम्यक्त्वं लभते इति नियमः।
ततश्च सम्यक्त्वानन्तरं तस्मिन्नेव काले तस्य ज्ञानं समीचीनं भवति। चारित्रं च यथा योग्यं समनुभूय मुक्तिमार्गस्थो मोक्षोपाय व्यापृतो वा भवति सः। जैन परंपरायां मुक्तिमार्गोऽसौ चतुर्थ गुणस्थानात् आरभ्य चतुर्दश गुणस्थान पर्यन्तं जीवेषु परिकल्पितो भवति प्रज्ञाप्यते खलु। सम्यक् दर्शनस्य सम्यक् ज्ञानस्य सम्यक् चारित्रस्य च समवेतत्वेनैव मुक्तिमार्गो भवति, न पुनः तेषां समवेतत्वेन त्रयाणाञ्च एतेषां स्वरूपादिकम् अत्र निर्दिश्यते। प्रथमं तावत् सम्यक् दर्शनम्। किं नाम सम्यक् दर्शनम्? आत्मनि श्रद्धागुणस्य अर्थपर्यायः समीचीनः स्यात् सम्यक् दर्शनम् उच्यते। न चात्र दर्शनेति शब्दो अत्र अवलोकनार्थकः ज्ञेयः। श्रद्धागुणपर्यायत्वात् श्रद्धाने प्रतीतौ वा रूढिङ्गतः सम्यक् श्रद्धानं सम्यक् दर्शनमिति अवगन्तव्यम्। विपरीताभिनिवेश व्यवच्छेदार्थमत्र सम्यक् इति विशेषणं विहितम्। अनेन ज्ञायते यत् तदेव श्रद्धानं सम्यक् दर्शनं स्यात् यदास्ते विपरीताभिनिवेशरहितं तत्त्वार्थ परिनिवेशितम् इति च इति कृत्वा सर्वदर्शन संग्रहकारः अपि लिखति यत्र विवृतं च योगदेवेन येन रूपेण जीवाद्यर्थो व्यवस्थितः तेन रूपेण अर्हता प्रतिपादिते तत्त्वार्थे विपरीताभिनिवेश रहितत्वात् अपर पर्यायं श्रद्धानं सम्यक् दर्शनम्। तथा च तत्त्वार्थ सूत्रं तत्त्वार्थ श्रद्धानं सम्यक् दर्शनम् इति। अत्र खलु श्री उमास्वामी विरचित तत्त्वार्थ सूत्रे प्रोक्तस्य चास्य सम्यक् दर्शन लक्षणस्य विशद व्याख्या पूज्यपाद देवनंदी भट्टाकलंक महर्षि विद्यानंद प्रभृतिभिः दार्शनिकैः विधत्ता भृशम्। तदनुसृत्य खलु अस्माभिरपि सम्यक् दर्शनम् अवगन्तुं शक्यते। तत्र तावत् तत्त्वार्थ श्रद्धानम् इत्यनेन ज्ञायते तत्त्वमेवार्थः तत्त्वार्थः अथवा तत्त्वेन सह अर्थः तत्त्वार्थः तस्य श्रद्धानं प्रतीतिर्वा विश्वासलक्षणा सम्यक् दर्शनम् अवगन्तव्यम्। प्रणिधान विशेषाहित द्वैविध्यजनित व्यापारं तत्त्वार्थ श्रद्धानम् इति वार्तिकेण भट्टाकलंकीयेन सुस्पष्टं ज्ञायते यत् सम्यक् दर्शनस्य प्रादुर्भूतिः आत्मनि प्रणिधान विशेषेण संभवति। प्रणिधान विशेषस्तावत् अतीन्द्रिय ज्ञानम इह प्रोच्यते। अंतो बाह्य निमित्त सन्निधाने सति आत्मनि निजात्म परिज्ञानात्मकम अतीन्द्रियम ज्ञानम प्रादुर्भवति यतो वै प्रतीति मूलको व्यापारः तत्त्वार्थ विषयकः यह प्रजायते तदुच्यते वै तत्त्वार्थ श्रद्धानं सम्यक् दर्शनम्। शास्त्रेषु सम्यक् दर्शनस्य विविधं परिभाषणं संजातम्, अतः तदपि अत्र विमृश्यते किंचित्। सम्यक् दर्शनस्य परिभाषणं सूरिभिः शास्त्रेषु विविधतया विहितं। तद्यथा सद्देव गुरुशास्त्राणां यथार्थं श्रद्धानं सम्यक् दर्शनं मिथ्यात्वादि सप्तकर्म प्रकृतीनाम् उपशमात् क्षयोपशमात् क्षयाद्वा जायमानं यथार्थ श्रद्धानं क्रमशः औपशमिक सम्यक् दर्शनं छायोपशमिक सम्यक् दर्शनं छायक सम्यक् दर्शनं च प्रोच्यते। अध्यात्म भाषया च सूरिभिः सम्यक् दर्शनं प्रख्यापितं प्रमुखतया आत्मश्रद्धानं सम्यक् दर्शनम् एव। आत्मविनिश्चितिस्तु सम्यक् दर्शनम् आत्मख्यातिस्तु सम्यक् दर्शनम् एव। शुद्ध जीव तत्त्वे श्रद्धानमिदम् एव इत्थम् एव इति श्रद्धानं सम्यक् दर्शनम् इति च। अत्र सर्वासु परिभाषासु एकविधत्वमेव ज्ञायते। तत्कथमिति उच्यते अहम् अस्मि खलु आत्मा परिपूर्णो निर्विकल्पो अखण्डश्च इति दृढतमो विश्वासः यतो वै प्रजायते स पुरुषार्थः तत्त्वार्थ श्रद्धानाय प्रतिबंध प्रत्यय मिथ्यात्वादि कर्म प्रकृति उपशमनाद्यर्थम स्वशुद्धात्म ख्यात्यर्थम निजात्म विनिश्चयार्थं च अलम भवति
इति कृत्वा विचार्यमाणे सति ज्ञायते स्वानुभूत्या समुद्भूतं सम्यक् दर्शनम् आत्मश्रद्धानम् एव स्वकीय श्रद्धागुणस्य सम्यक् परिणामः इति। यतो हि तत्त्वार्थश्रद्धानम् इत्यनेनैव प्रोक्तं वर्तते आत्मश्रद्धानम् इति। तच्च आत्मश्रद्धानम् अनुभूत्यैव प्रजायते। तथा हि जीवादि सप्ततत्त्वेषु जीवतत्त्वं स्वशुद्धात्मा एव ज्ञायक भावत्वेन प्ररूपितम्। आत्मा एव निर्जीव कर्म संयोगेन जन्म मरणादिकं विधाय संसरति। तच्च संसरणं निजात्मनि जायमानैः मोह रागादिभिः आश्रवैः मनोवाक्काय कर्मभिश्चैव संभवति। ततो वै बन्धभावम् आप्नोति आत्मा एव। आत्मैव च मोहादि परिणतिं विहाय वीतरागत्वञ्च स्वकीयं स्वीकृत्य आश्रव निरोधात्मकेन संवर परिणामेन परिणमते। अत्र खलु परद्रव्यादिकं प्रति व्याप्रियमाणं स्वकीयम् उपयोगं स स्वस्मिन्नेव संवृणोति। आत्मा एव स्वपरिणतौ शुद्ध पुरुषार्थस्य अभिवृद्धेः संचितानि कर्माणि निर्जरयति यथाक्रमेण। आत्मा एव च शुद्धोपयोग पुरुषार्थस्य परिपूर्णतायां सुस्थिरतायाम् एव मुक्तिं लभते न अन्यत् इति प्रकारेण विचिन्त्य तत्त्वानि च समधिगम्य जीवतत्त्वं विज्ञातुं श्रद्दधातुं च प्रणिधान विशेषेण स्वकीयेन अतीन्द्रियोपयोगेन निर्विकल्पं परिपूर्णं च स्वात्मानं जानीते। ततश्च तत्क्षण एव तत्रात्मश्रद्धानं प्रादुर्भवति सम्यक् दर्शन रूपेण इति। तत्त्वार्थश्रद्धानम् इति लक्षणम् अध्यात्म भाषया प्रोक्त परिभाषणैः नैव विरुध्यते। तत् सत्त्वे एव प्रतिबंध प्रत्यय मिथ्यात्वादीनाम् उपसमादयः संभवन्ति। अतः औपशमिकादि परिभाषणम् अपि नैव तत्प्रतियोगी इति ज्ञातव्यम्। सम्यक् तु सत्त्वे खलु संसारीषु सद्देव गुरूणां यथार्थं श्रद्धानं भवत्येव। तच्च लोके सम्यक् दर्शनस्य परिचायकम् अपि भवति। माधवाचार्यः सर्वदर्शन संग्रहे सम्यक् दर्शनं विज्ञापयितुं श्लोको अयम् उक्तः। रुचिजिनोक्त तत्त्वेषु सम्यक् श्रद्धानमुच्यते जायते तन्निसर्गेण गुरोरधिगमेन वा। अत्र रुचिस्तावत् प्रतीति स्वरूपः श्रद्धाभावः। रुचिर्यस्य प्रजायेत जिनोक्त तत्त्वेषु भृशम् उपर्युक्त प्रकारेण तस्य भवति यत् श्रद्धानं तत्त्वरुचिरूपं सम्यक्त्वं तद् इति ज्ञेयम्। यदि तत् निसर्गेण जायते अर्थात् गुरूणाम् उपदेशेन बिना स्वयमेव जायते तर्हि निसर्गजं सम्यक्त्वम् उच्यते। यदि गुरोः अधिगमात् जायते तर्हि तद् अधिगमजं सम्यक् दर्शनं प्रज्ञप्तम्। सम्यक् दर्शनस्य पात्रता कुत्र भवति इति विचार्यते। इदानीं सम्यक् दर्शनस्य प्रादुर्भावः संसारीषु संगी पंचेन्द्रियजीवेषु मनुष्य त्रियग देव नारकेषु योग्यतया भवितुमर्हति। सा च योग्यता पंचलब्धि पुरुषार्थ परिमिता ज्ञेया। क्षयोपशम लब्धि, विशुद्धि लब्धि, देशना लब्धि, प्रायोग लब्धि, करण लब्धिश्च इति पंचलब्धयः सम्यक् प्रादुर्भाव पुरुषार्थे अवश्यं भवन्ति इति ज्ञेयम्। तत्र सम्यक्त्वं लब्धुं पुरुषार्थे यः कश्चन संगी पंचेन्द्रियः स्वकीयां बुद्धिं नियोजयति ततश्च देवगुरुधर्म शरणागतत्वात् मंदकषायत्वाच्च लब्ध विशुद्धिश्च भूत्वा तत्वदेशनां लभते। ततश्च तत्वार्थविद भूत्वा स्वपरभेद विज्ञान धारया चिंतयति। ततश्च परेषां चिंतया विमुक्तः सन् स्वचिंतन रतो भवति। पर विकल्पांश्च समागतान् त्यजति। एवं खलु पुरुषार्थे चेत सावधान मनसा स्वात्म विकल्प परः एव जायते। तत्र तस्य अधो अपूर्वा निर्वृत्तिकरण परिणामैः विकल्प शांति भवति। विकल्प शांतिं विधाय सा स्वानुभूतिं लभते। यतः स्वानुभूतितः सम्यक् दर्शनं जायते।
अत्र पंचलब्धि परेषु जीवेषु ये जीवाः सम्यक् लब्धि पुरुषार्थे सफला भविष्यन्ति तेषु तत्वदेशनां स्वयं अधिगम्य ये अग्रे सरन्तः आसन् ते निसर्गज सम्यक् दृष्टयः प्रोच्यन्ते ये च तत्वदेशनां गुरोः अधिगम्य अग्रे सरन्तः अभूवन् ते ज्ञातव्याः अधिगमज सम्यक् दृष्ट्याः इति। एवं सम्यक् दर्शन विषये अस्माभिः किञ्चित् विचारितं। साम्प्रतं सम्यक् ज्ञानं किम् अस्ति प्रोच्यते। सम्यक् ज्ञानं सर्वसौख्यप्रदायी दृश्यते। सम्यक् ज्ञानेनैव क्रोधादिभ्यः निवृत्तिः सम्भवति। दुष्प्रवृत्तयश्च पलायन्ते जीवनात्। मुक्ति पुरुषार्थ दिशापि सज्ञान महत्वं सर्वातिशयेन राराजते। यतो हि ज्ञात्वा जीवः श्रद्धधते समाचरते च। सम्यक् ज्ञान प्रभावेणैव साधकः क्षणमात्रमेव तावन्ति कर्माणि विधुनोति यावन्ति कर्माणि अज्ञः जीवः तपश्चरणम् अपि विधाय लक्षकोटिषु भवेषु नैव क्षपयितुम् अर्हति। अतः ज्ञायते ज्ञान शून्य तपो विधानेन किमपि न भवति इति वचसा वक्तुं शक्यते। सज् ज्ञानादृते मुक्तिर्नास्ति कस्यचिदपि। सम्यक् ज्ञानेनैव जीवो वै निर्णेतुम् अर्हति किं सत्यं किं वा असत्यं किं करणीयं किं वा नैव करणीयं किम् अस्ति उपादेयं किञ्चास्ति हेयम् इति। जैन परंपरायां ज्ञानं पुनः आत्मनो अविनाभावी तादात्म्यं स्वरूपं येन सर्वेपि स्थावर जंगमाः जीवाः ज्ञातुं प्रभवन्ति यथा यथम्। ज्ञानेनैव विदन्ति जनाः अयम् आत्मा अनात्मा वा। आत्मा चेत् बहिरात्मा अंतरात्मा परमात्मा वा। मनुष्यो देवो नारकी त्रियग् वा। जीवो अयं ज्ञानेनैव विज्ञाय निश्चिनोति सुखम इदं दुःखं वा। सुखेन सुखी भवति जीवः दुःखेन च दुखी स्वयं भवति। कथं खलु जीवो बध्नाति कर्माणि कथं च तानि निर्जरयति इति ज्ञानमेव समाधत्ते। ज्ञानमेव संसारिणः भोगाय योगाय वा सज्जीकरोति। भोगकारिणा ज्ञानेन च जीवः संसरति योगशालिना च ज्ञानेन विमुच्यते। ज्ञानं खलु संसारीषु भवति पक्षपातहीनं वस्तु स्वरूप प्रज्ञापकं यथार्थकं भोगवासना रहितं सत्यान्वितं जितेन्द्रियञ्च यदि स्यात् तर्हि अवश्यमेव सुखकरं भवति। सम्यक् ज्ञानस्य लक्षणं शास्त्रकारैः बहुधा वदन्ति। तत्र प्रथमं श्रीमाधवाचार्यः भासते। यथावस्थित तत्त्वानां संक्षेपाद् विस्तरेण वा यो अवबोधस्तमत्राहु सम्यक् ज्ञानं मनीषिणः। जगति खलु जीवादयो पदार्थाः बहुविधाः अस्माभिः दरीदृश्यन्ते। तेषां पदार्थानाम् अस्ति खलु यः स्वभावः स्वकीयः स्वकीयः विविधश्च। येन वै स्वभावेन एव प्रत्येकमपि पदार्थः वरीवर्ति स्वस्वभावं कदापि न जहाति कश्चन पदार्थः। एवं हि सर्वे पदार्थाः स्वकीयैः वै भावैः गुणधर्मैः वा व्यवस्थिताः ज्ञायन्ते। तेषाम् उपयोगः प्रयोगो वा तत्तत्स्वभाव मर्यादया एव संभवति न अन्यथा इति विनिश्चित्य वक्तुं शक्यते। यत् तद् एव ज्ञानं सम्यक् ज्ञानं स्यात् यत् खलु जीवादीन् पदार्थान् तथैव जानीते यथा ते वास्तविक रूपेण व्यवस्थिताः सन्तः विद्यन्ते। यदि कल्पनोत्थितान् अविद्यमानान् अपि पदार्थान् जानाति किमपि ज्ञानं तर्हि तत् स्यात् मिथ्या ज्ञानम् इति। सम्यक् ज्ञानं तावत् विद्यमानान् सद्भूतान् वा प्रत्यक्ष परोक्ष गोचरान् पदार्थान् वै संशय विपर्यानध्यवसायैः विना मोहादि शून्यतया जानीते। ये सन्ति एव न पदार्थाः जगति नैव च आसन् कदाचित् न वा भविष्यन्ति तेषां प्रख्यापकं ज्ञानं कथं हि सम्यक् स्यात् नैव स्यात् इति सिद्ध्यति।
तथापि काल्पनिक राद्धान्त परिपुष्टेन काल्पनिकाः एव पदार्थाः कैश्चित् प्रतिपाद्यन्ते तन् महद् आश्चर्यम् एव प्रतिभाति नास्ति तत्र सत्यं प्रमाणितम् इति। सम्यक् ज्ञानेनैव सत्यं प्रमाणीक्रियते तच्च नास्ति वस्तु स्वरूप सद्भाव विरोधी इति निश्चेयम्। श्री माधवाचार्योऽपि सुस्पष्टं पूर्वोक्त श्लोके निगदितवान् एवं यथा अवस्थितानि सन्ति तत्त्वानि पदार्थाः वा तेषाम् अवबोधः परिज्ञानं वा संक्षेपेण भवतु विस्तारेण वा भवतु तत्सम्यक् ज्ञानं स्यात् इति मनीषिणां मतम्। जैन वाङ्मयेऽपि सम्यक् ज्ञानं परिभाषयितुं यानि वाक्यानि समुपलभ्यन्ते तेभ्यः अत्र उच्यते। तत्र प्रथमं वाक्यं जीवादि तत्त्वानि यथा अवस्थितानि तेषां संशय विपर्यानध्यवसाय रहितो नय प्रमाण विकल्प पूर्वकः तथावबोधः सम्यक् ज्ञानम् उच्यते। अपरञ्च वाक्यं स्वपर पदार्थानां संशय विमोह विभ्रम विवर्जितं ज्ञानं सम्यक् ज्ञानम्। अन्यच्च वाक्यं शुद्धात्मनो निरुपाधि स्वसंवेदन लक्षण भेद ज्ञानेन मिथ्यात्व रागादि सर्व विभावेभ्यः पृथक् परिच्छेदनं सम्यक् ज्ञानम्। अन्यच्च संशय विपर्यानध्यवसाय रहिततया याथा तथ्यम् अन्यूनम् अनतिरिक्तं वस्तु स्वरूपं यज्जानाति तत् सम्यक् ज्ञानम् इति। जैन वाङ्मये सम्यक् ज्ञानस्य पञ्चभेदाः प्ररूपिताः सन्ति तदर्थम् उच्यते। सर्वदर्शन संग्रहकारः अपि तानि एव पञ्च ज्ञानानि सम्यक् ज्ञानत्वेन प्रोक्तवन्तः। तज्ज्ञानं पञ्चविधं मतिसुतावधि मनः पर्याय केवल भेदेन तदुक्तं मतिसुतावधि मनः पर्याय केवलानि ज्ञानम् इति। अस्य अर्थः ज्ञानावरण क्षयोपशमे सति इंद्रिय मनसि पुरस्कृत्य व्यापृतः सन् यथार्थं मनुते सा मति। ज्ञानावरण क्षयोपशमे सति मतिजनितं स्पष्टं ज्ञानं श्रुतं सम्यक् दर्शनादि गुणजनित क्षयोपशम निमित्तम् अवच्छिन्न विषयं ज्ञानम् अवधि ईर्यान्तराय ज्ञानावरण क्षयोपशमे सति परमनोगतस्य अर्थस्य स्फुटं परिच्छेदं ज्ञानं मनः पर्यायः। तपः क्रिया विशेषान्यत् अर्थं सेवन्ते तपस्विनः तज्ज्ञानम् अन्य ज्ञाना संसृष्टं केवलम्। एतेषां खलु पञ्चभेदानां मतिसुतावधि मनः पर्याय केवलानां विवेचनम् अत्र किञ्चित् प्रस्तूयते। संसारी जीवेषु यथा योग्यतया पंचेन्द्रियाणां मनसश्च निमित्तेन मतिज्ञानावरण कर्म क्षयोपशमे सति जायमानं यज्ज्ञानं तदुच्यते मतिज्ञानम्। अवग्रहः इह अवायः धारणा च इति चत्वारो भेदाः सामान्येन प्रोच्यते। अस्य द्वादश विध विषय भेदात् इंद्रिय मनो निमित्तोपकरण भेदाच्च परस्परं सम्मिल्य 37,300 भेदाः भवन्ति। विशेषतस्तु मति स्मृति संज्ञा चिंताभिनिबोध भेदात् असंख्याताः भेदाः भवितुम् अर्हन्ति मतिज्ञानस्य। श्रुतज्ञानं तावत् संसारी जीवेषु इदं ज्ञानं श्रुतज्ञानावरण कर्म प्रकृत्युपशमे सति मतिज्ञानानन्तरं तदभिज्ञात विषयेषु तद्विशिष्टं खलु जानाति यत् श्रुतज्ञानम् उच्यते। द्रव्य भाव भेदापेक्षया द्विविधं भवति। तत्र भावश्रुतं ज्ञानात्मकं द्रव्यश्रुतं च वचनात्मकं ज्ञेयम्। द्रव्यश्रुतस्य च द्वौ भेदौ प्रज्ञप्तौ स्तः अंग प्रविष्टम अंग बाह्यंच। तत्र प्रथमस्य आचारांगादयः 12 भेदाः अंग बाह्यस्य 10 वैकालिकादयः बहवः भेदाः प्रज्ञप्ताः सन्ति। इदानीम् अवधिज्ञानम्। अवधिज्ञानावरण क्षयोपशमे सति संगी पंचेन्द्रिय जीवेष्वेव यथा योग्यं नर नारक सुर त्रियक्षु जायमानं द्रव्य क्षेत्र काल भाव मर्यादया केवलं मूर्त पदार्थं यज्जानाति ज्ञानं तद अवधि ज्ञानं ज्ञेयम्। इदं भव प्रत्ययत्वेन गुण प्रत्ययत्वेन च द्विविधं प्रोच्यते। तत्र मुख्य गुण विवक्षया विभागोऽयं स्वीकर्तव्यः। देवनारकेषु सर्वेषु भव प्रत्ययः केषुचित् त्रियंच मनुष्येषु गुण प्रत्ययः इति। वस्तुतः
तत्र भव प्रत्ययेन सह क्षयोप्सम स्वरूपः गुण प्रत्ययोपि देवनारक जीवेषु भवति। एवमेव मनुज त्र्यक्षु गुण प्रत्ययत्वेन सह मनुष्य भवः त्र्यक भवो भवत्येव। देवनारक भवे सत्वे अवधि ज्ञानम भवत्येव यथा तथा नास्ति नियमो मनुष्य त्र्यक भव सत्वे तत्स्यात् इति कृत्वा तत्र क्षयोप्सम हेतुरेव प्रमुखायते गुण प्रत्यावधि ज्ञानम षड्विधम प्रज्ञाप्यते। अनुगामी गुण प्रत्यावधि ज्ञानम, अननुगामी प्रत्यावधि ज्ञानम, अवस्थितम अवधि ज्ञानम, अनवस्थितम अवधि ज्ञानम, वर्धमानम अवधि ज्ञानम, हीयमानं च अवधि ज्ञानम। अपि च अवधि ज्ञानस्य त्रयो भेदाः ज्ञातव्याः भवन्ति यथा देशावधि, परमावधि, सर्वावधिश्च। मनः पर्याय ज्ञानम, मनः पर्याय ज्ञानावरण कर्म प्रगति क्षयोपशमे सति स्वद्रव्य काल भाव मर्यादायां परकीय मनोगतम चिंतितम अचिंतितम अर्धचिंतितम अनेक मूर्त पदार्थ विषयकम भेदगतं च सज्ज्ञानम अतीन्द्रियम सज्जानाति तदुच्यते मनः पर्याय ज्ञानम। इदंच ज्ञानम ऋजुमति मनः पर्याय ज्ञानम विपुलमति मनः पर्याय ज्ञानम इति कृत्वा द्विविधं प्रोच्यते। इदं ज्ञानं रिद्धि संपन्नेषु मुनिवरेषु एव भवति केषाञ्चित् न सर्वेषु भवति। केवल ज्ञानम ज्ञानावरण कर्मणां सर्वथा क्षयात् जायमानम अतीन्द्रियम ज्ञानम केवलम असहायी सत् सर्वान् लोकालोक गतान् पदार्थान् भूत भावी पर्याय संयुतान् युगपत् जानाति तदुच्यते केवल ज्ञानम। इदं ज्ञानम मुक्त जीवेषु अर्हत सिद्ध परमेष्ठीषु स्वकीयं स्वकीयं भवति। अनेनैव ज्ञानेन अर्हत सिद्ध परमेष्ठिना सर्वज्ञाः प्रोच्यन्ते। सम्यक् ज्ञानं प्रमाण परिधौ कीदृशं तत्प्रोच्यते। जैन परंपरायां सम्यक् ज्ञानं प्रमाणम उच्यते। तच्च स्वपरावभासी स्वपूर्वार्थ व्यवसायात्मकञ्च ज्ञेयं तच्च द्विविधं प्रत्यक्ष परोक्ष भेदात्। अत्र पंचविध सम्यक् ज्ञानेषु मतिश्रुत ज्ञाने परोक्ष प्रमाणे परिगणते स्तः। तदन्यत् अवधि मनः पर्याय केवलानि तु प्रत्यक्ष प्रमाणत्वेन स्वीकृतानि सन्ति। सर्वदर्शन संग्रहकारा एवमेव लिखति। तत्र आद्यं परोक्षं प्रत्यक्षमन्यत् तदुक्तं विज्ञानं स्वपराभासी प्रमाणं बाधवर्जितं प्रत्यक्षंच परोक्षंच द्विधा ज्ञेयं विनिश्चयात्। अस्य प्रत्यक्ष प्रमाणस्य परोक्ष प्रमाणस्य च भेदाः सविस्तरेण शास्त्रेषु प्राप्यन्ते। सम्यक् चारित्र विषये उच्यते। सम्यक् चारित्रं खलु धर्मो मुक्तेः अविनाभावी कारणम् अस्ति। आत्मनः समत्व परिणामः वीतरागत्वानुगुम्फितः यः आत्मनि प्रादुर्भवति सा धर्मः ज्ञातव्यः। यतो वै धर्मेण मोहक्षोभ परिणामाः आत्मनि नैव जायन्ते ततः एव धर्म परिणामात् पलायन्ते कषाय भावाः। चारित्र योगेन भृशं ततश्च सुखानुभूतिः प्रतिक्षणं समेधते। सम्यक् चारित्रस्य परिभाषणं कर्तुं भट्टाकलंक महोदयः वदति। संसार कारण विनिवृत्तिं प्रत्यागूर्णस्य ज्ञानवतो बाह्याभ्यंतर क्रिया विशेषोपरमः सम्यक् चारित्रम् इति। अत्र स्वसमय प्रवृत्ति रूपं स्वरूपे चरणं चारित्रम् अपि ज्ञातव्यम्। सर्वारंभ परिग्रह सावद्य कर्मणां परित्यागात् कषाय चक्र विरहिता पुण्य पाप हाना निजात्मोत्थान निजात्मोत्थ नैर्मल्योदासीन परिणतिः चारित्रम् अस्ति। निश्चय व्यवहार नय दिशा काश्चन परिभाषाः अत्र श्रावयामि। प्रथमं स्वस्मिन्नेव खलु ज्ञान स्वभावे निरंतर चरणात् यदा चरणं भवति तदुच्यते चारित्रमिति। हिंसादि पंच पाप प्रणालीभ्यः विरतिः विरमणं वा चारित्रम्। अन्यत् दृष्ट श्रुतानुभोगाकांक्षा प्रभृति समस्ताप ध्यान रूप मनोरथ जनित संकल्प विकल्प जाल त्यागेन आत्मसुखरतस्य संतुष्टस्य तृप्तस्य एकाकार परम रसी भावेन द्रवीभूत चित्तस्य पुनः पुनः स्थिरीकरणं चारित्रमिति। अन्यच्च
यो हि माया मिथ्यात्व निदान शल्य प्रभृति समस्त चिंता जाल त्यागेन निज शुद्धात्म स्वरूपे परमानंद सुख रसास्वाद तृप्तः भूत्वा तिष्ठति स पुरुषः एव अभेदेन निश्चय चारित्रम। रागादि परिणम ही चारित्रम। चारित्र मोहोप समाधि साधनेन स्वशक्त्या वा आत्मनः कर्मादान कारण निर्वृत्ति ही चारित्रम उच्यते। सम्यक चारित्रम सराग वीतराग भेदात द्विविधम प्रोक्तम। सरागम चारित्रम वीतरागं च चारित्रम। व्रति समिति गुप्ति स्वरूपाचरणम सराग चारित्रम भवति। स्वसंवेदन शुद्धात्मानुभूति परिणामो परम वीतराग चारित्रम ज्ञातव्यम। औपसमिक चारित्रम छायोपसमिक चारित्रम छायिक चारित्रम अपि भवति। संयमः सम्यक् चारित्रे परिगणितः। तस्य संयमस्यपि पञ्चभेदाः सन्ति। सामायिकच्छेदोपस्थापना परिहार विशुद्धि सूक्ष्म सांप्रायाः संयमस्य पञ्चभेदाः अवगन्तव्याः। अपि च सम्यक्त्वाचरणं संयमाचरणं च भेदद्वयं सूरिभिः स्वीकृतं वर्तते। तत्र निरागाराणां संयमाचरणं भवति। सागाराणां गृहस्थानां च कृते सम्यक्त्वाचरणं चारित्रं प्रोक्तम् आस्ते। चारित्र परिपालने अहिंसा महाव्रतम अहिंसाणुव्रतम सत्य महाव्रतम सत्याणुव्रतम वा अचौर्य महाव्रतम अचौर्याणुव्रतम वा ब्रह्मचर्य महाव्रतम ब्रह्मचर्याणुव्रतम वा परिग्रह परिमाणव्रतम अथवा अपरिग्रह व्रतम आवश्यकं भवति। एतेषां व्रतानां परिपालने गुणः समुद्भावयितुम् उत्तरगुणाः अपि स्वीकृताः भवन्ति। सर्वसावद्य योगानां त्यागः चारित्रमुच्यते। कीर्तितं तद् अहिंसादि व्रतभेदेन पञ्चदा। अहिंसा सुनितास्तेय ब्रह्मचर्या परिग्रह न यत् प्रमाद योगेन जीवितव्यपरोपणं चराणां स्थावराणां च तद अहिंसा व्रतं मतम्। प्रियं पथ्यं वचः तथ्यं सुनृतं व्रतमुच्यते। तत्तथ्यमपि नो तथ्यम् अप्रियं चाहितं च यत् अनादान मदत्तास्तेय व्रतमुदीरितं। बाह्याः प्राणाः नृणाम् अर्थो हर्तां तं हताहिते। दिव्यौदारिक कामानां कृतानुमतकारितैः मनोवाक्कायतः त्यागो ब्रह्माष्टदशधा मतम्। सर्वभावेषु मूर्छायाः त्यागः स्याद् अपरिग्रह यत् सत्स्वपि जायेत मूर्छया चित्त विप्लवः। एवं हिंसादि पंच पापानां परित्यागाय चारित्रम् अस्माकं कृते उपकाराय भवति। एवं अस्माभिः अत्र सम्यक् दर्शनं सम्यक् ज्ञानं सम्यक् चारित्रं च यथा सर्वदर्शन संग्रहे विचारितं तथैव विश्लेषितं। शास्त्रेभ्यः रत्नत्रयात्मकं धर्मं श्रुत्वा अस्मासु चेतना जागर्ति। चेतना जागरणेन यदि वयम् अस्माकं जीवनं परिलक्षयामः तर्हि अस्माकं जीवनात् पापाचारः विगलेत। पापाचारस्य पलायनं स्यात्। जीवने सदाचारः समाविशति। सदाचार बलात् अस्माकं जीवनं परेषां कृते अपि उपकाराय भवितुम् अर्हति। स्वस्य कृतेपि हिताय भवितुम् अर्हति। अस्माकं हितं सुखमेव वर्तते। नास्ति दुःखं पापेभ्यः दुःखमेव लभते जनः। पाप त्यागात् एव दुःखम् अपहर्तुं शक्नोति। पापानि कथं त्यजते न सम्यक् ज्ञानेन विना। पापानि त्यक्तुं कोऽपि प्रभवति। कुतः यदि जनाः स्वीकुर्वन्तु हिंसाकरणं नास्ति दोषाय। असत्यवादेन किमपि न भवति। चौर्यकर्मणा नास्ति काचित् हानिः। ब्रह्मचर्यं त्यक्त्वा अथवा कुशीलसेवनेन किमपि दोषो न जायते। अथवा
जगति विद्यमानानां पदार्थानां मूर्छया ये सन्ति जगति पदार्था ते सर्वे मम पार्श्वे स्युः अहमेव तान् पदार्थान् भोक्तुम् अर्हः इति विचार्य ये जनाः जगति वर्तन्ते तृष्णया ते अतीव दुःखेन ताडिताः प्रतीयन्ते दुःखिताः सन्ति आकुलितचित्ताः ते कुत्रापि सुखं लब्धुं नार्हन्ति। मन्दिरेऽपि गच्छन्तु, गुरु समीपे गच्छन्तु, आश्रमेषु निवसन्तु, शास्त्राणि पठन्तु, यदि पापाचारात् निवृत्ति न स्यात् तर्हि कोऽपि लाभो नास्ति अस्माकं जीवनस्य। अतः तत्र मूर्छाभावः एव कल्पते। मूर्छातः मोहः प्रजायते, मोहात् रागद्वेषादयः, रागद्वेषाभ्यां पक्षपातः जायते, पक्षपातात् अज्ञानं प्रबलायते, अज्ञानात् यदाचरणं भवति अस्मासु जीवने तदाचरणं दुःखाय एव भवति। रत्नत्रय धर्मः इति कृत्वा अस्माभिः सम्यक् दर्शन विषये, सम्यक् ज्ञान विषये, सम्यक् चारित्र विषये यत् ज्ञातवन्तः वयं तेन अस्माकं जीवनं सुखकारी भवितुम् अर्हति इति सम्।